पूरयामि सन्नो देवीर्विष्टयो आपो भवन्तु पितये संजोरभीश्रवन्तुनाः वसुधादिभ्यै नमः। ॐ नमो पञ्चजन्याय विद्महे पावमानाय धीमहि तन्नो शङ्खः प्रचोदयात्। ॐ वामे शङ्खवजति शङ्खिध्वनि मृदङ्गे ललिता साधु ताण्डवनृत्यकारिणीं भगवती मातश्री त्रिपुराम्बिका। वामे पञ्चजन्यं शङ्खे महाभगवती पवित्रे ब्रह्मदेशा साधु ब्रह्मपीठे सिंहासने हे माता जगदम्बिका। शङ्खाय नमः मन्त्रपुष्पं समर्पयामि। नमस्कार नमो नमः। ॐ नमो भगवते शङ्खन्ते घण्टिशोधनम्। ॐ जगद्घण्टात्मने नमः। ॐ नमः ह्रीं नमः ऊर्ध्वे गरुडाय। ॐ मध्ये ब्रह्मणे। ॐ तत् अधदेशे कालरात्रिदिव्ये घण्टं पूजयामि। गरुडाङ्किता घण्टाय नमः। गरुडमङ्गम् अङ्कुशमुद्राणं प्रदर्शयेत्। वामम् उपजमनादिकृशाणाः मध्ये सूत्रवेष्टनम्। ॐ नमो गरुडाङ्किताय नमः। घण्टां चालयेत्। चन्दन सिन्दूर शङ्खानं गर्जे घण्टं नादेः प्रबदलं। नाही, शङ्ख घंटा बजतो। ॐ टिंग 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 शब्दं गड गड गडिता घण्टनादे महोतां प्रेते रक्षसवेतालं सवहत वनिता श्मशाने स्वक्रीडा राजे चन्द्रद्योते मणिमयमण्डपे ऊर्ध्वङ्गिनी शोभितम् साधु ब्रह्मघण्टिं भगवती कालरात्रि नमस्ते। कालरात्रि घण्टाङ्किताय नमः। गरुडाङ्किताय घण्टाय नमः। शङ्खध्वनिघण्टाय नमः। महाघण्टाय नमः। मन्त्रपुष्पं समर्पयामि। कुशेनं वरुणं पूजयामि। खाली नको शॉर्ट.